अथ श्री भास्कराष्टकम्। श्रीपद्मिनी समर्णोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरिजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्तास्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमखसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगवतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलात्मकृपाविलासै दीर्घायुरथर्बलवीर्यसुतादिकानि। अथ श्री सूर्यस्तोत्रम्। देवा ऊचुः। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिःस्वरूपाय विशुद्धायामलात्मने चक्रिणे सङ्गिने धाम्ने साङ्गिणे पद्मिने नमः। वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्वायापि स्वरूपायात्ममूर्तये सर्वकारणभूताय निष्ठाये ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथादीनकृते नमः। सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं। ब्रह्माण्डं सचराचरं त्वं दंसुभिरिदं स्पृष्टं सर्वसञ्जायते शुचिः। क्रियते तत्क्वरः स्पर्शां जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन् संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यज्जुंस्ते तानि चान्यतः। सकलानि च सामानि निपतन्तिं त्वदङ्गतः ऋङ्गयस्त्वं जगन्नाथ त्वमेय च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं स्तोतव्यं श्रद्धया नरैः शिष्यो भूत्या समाधिस्थो दत्त्वा देयं गुरोरपि। अथ श्री आदित्यकवचम्। श्री गणेशाय नमः। ॐ अस्य श्री आदित्यकवचे स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदी छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणि। उरु पातु सुरश्रेष्ठो जानुनि पातु भास्करः जङ्घे पातु च मार्तण्डौ गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते। आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः। कृतकृत्यो भवत्तदा। ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीपद्मिनी समरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरिजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्तास्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिर्निर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमखसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानां इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगवतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलात्मकृपाविलासै दीर्घायुरथर्बलवीर्यसुतादिकानि। अथ श्री सूर्यस्तोत्रम्। देवा ऊचुः। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिःस्वरूपाय विशुद्धायामलात्मने चक्रिणे संगिने धाम्ने साङ्गिणे पद्मिने नमः। वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्वायापि स्वरूपायात्ममूर्तये सर्वकारणभूताय निष्ठाये ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दीनकृते नमः। सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं। त्वं दंसुभिरिदं स्पृष्टं सर्वसञ्जायते शुचिः। क्रियते तत्क्वरः स्पर्शां जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन् संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यज्जुंस्ते तानि चान्यतः। सकलानि च सामानि निपतन्तिं त्वदङ्गतः रिङ्गयस्त्वं जगन्नाथ त्वमेय च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः। निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं स्तोतव्यं श्रद्धया नरैः। शिष्यो भूत्या समाधिस्थो दत्त्वा देयं गुरोरपि। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचे स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदी छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो गृहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु श्रीकृणि। उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डौ गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं। सत्त्वप्रधानं शुक्लाख्यं। वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीपद्मिनी समरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरिजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्तास्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिर्निर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमखसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगवतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलात्मकृपाविलासै दीर्घायुरथर्बलवीर्यसुतादिकानि। अथ श्री सूर्यस्तोत्रम्। देवा ऊचुः। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिःस्वरूपाय विशुद्धायामलात्मने चक्रिणे संगिने धाम्ने साङ्गिणे पद्मिने नमः। वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्वायापि स्वरूपायात्ममूर्तये सर्वकारणभूताय निष्ठाय ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथादीनकृते नमः। सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वं दंसुभिरिदं स्पृष्टं सर्वसञ्जायते शुचिः। क्रियते तत्क्वरः स्पर्शां जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन् संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यज्जुंस्ते तानि चान्यतः सकलानि च सामानि निपतन्तिं त्वदङ्गतः ऋङ्गयस्त्वं जगन्नाथ त्वमेय च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं स्तोतव्यं श्रद्धया नरैः शिष्यो भूत्या समाधिस्थो दत्त्वा देयं गुरोरपि। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचे स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदी छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणे उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डौ गलं पातु त्विषां पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहयोत्थाय। दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीपद्मिनी समरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरिजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्तास्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमखसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगवतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलात्मकृपाविलासै दीर्घायुरथर्बलवीर्यसुतादिकानि। अथ श्री सूर्यस्तोत्रम्। देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिःस्वरूपाय विशुद्धायामलात्मने चक्रिणे संगिने धाम्ने साङ्गिणे पद्मिने नमः। वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्वायापि स्वरूपायात्ममूर्तये सर्वकारणभूताय निष्ठाये ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथादीनकृते नमः। सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वं दंसुभिरिदं स्पृष्टं सर्वसञ्जायते शुचिः। क्रियते तत्क्वरः स्पर्शां जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन् संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यज्जुंस्ते तानि चान्यतः। सकलानि च सामानि निपतन्तिं त्वदङ्गतः ऋङ्गयस्त्वं जगन्नाथ त्वमेय च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं स्तोतव्यं श्रद्धया नरैः शिष्यो भूत्या समाधिस्थो दत्त्वा देयं गुरोरपि। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचे स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदि छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु श्रीकृणि उरु पातु सुरश्रेष्ठो जानुनि पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीपद्मिनी समरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरिजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्तास्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमखसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानां इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगवतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च। तत्र स्थिराणि कमलात्वकृपाविलासै दीर्घायुरथर्बलवीर्यसुतादिकानि। अथ श्री सूर्यस्तोत्रम्। देवा ऊचुः। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिःस्वरूपाय विशुद्धायामलात्मने। चक्रिणे संगिने धाम्ने सांगिणे पद्मिने नमः। वरिष्ठाय वरेण्याय परस्मै परमात्मने। नमोऽखिलजगद्वायापि स्वरूपायात्ममूर्तये। सर्वकारणभूताय निष्ठाये ज्ञानचेतसां। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे। भास्कराय नमस्तुभ्यं तथादीनकृते नमः। सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया। भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं। त्वं दंशुभिरिदं स्पृष्टं सर्वसञ्जायते शुचिः। क्रियते तत्क्वरः स्पर्शां जलादीनां पवित्रता। होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन् संयोगी जगदेतत्त्वदंशुभिः। ऋचस्ते सकला ह्येता यज्जुंस्ते तानि चान्यतः। सकलानि च सामानि निपतन्तिं त्वदङ्गतः। ऋङ्गयस्त्वं जगन्नाथ त्वमेय च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः। निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं स्तोतव्यं श्रद्धया नरैः। शिष्यो भूत्या समाधिस्थो दत्त्वा देयं गुरोरपि। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचे स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदी छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं। श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो गृहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो। नाभिं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु श्रीकृणे। उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डौ गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीपद्मिनी समरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं। नीरिजसम्भवमुकुन्दशिवस्वरूपं। श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तं। आनन्दरूपमणिमादिकसिद्धिदं च। आद्यन्तमध्यरहितं च शिवप्रदं त्वां। श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्तास्वमभ्रमणिमाश्रितपारिजातं। जाम्बूनदाभमतिर्निर्मलदृष्टिदं च। दिव्याम्बराभरणभूषितचारुमूर्तिं। श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं। संसारगाढतमसागरतारकं च। हंसात्मकं निगमवेद्यमहस्करं त्वां। श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च। भक्तप्रियं सकलसाक्षिणमप्रमेयं। सर्वात्मकं सकललोकहरं प्रसन्नं। श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमखसञ्चयनाशकं च। तापत्रयान्तकमनन्तसुखप्रदं च। कालात्मकं ग्रहगणेन सुसेवितं च। श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च। दृष्टिप्रदं परमतुष्टिदमाश्रितानां। इष्टार्थदं सकलकष्टनिवारकं च। श्रीभास्करं मृगवतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च। छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलात्मकृपाविलासै दीर्घायुरथर्बलवीर्यसुतादिकानि। अथ श्री सूर्यस्तोत्रम्। देवा ऊचुः। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिःस्वरूपाय विशुद्धायामलात्मने चक्रिणे संगिने धाम्ने सांगिणे पद्मिने नमः। वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्वायापि स्वरूपायात्ममूर्तये सर्वकारणभूताय निष्ठाये ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथादीनकृते नमः। सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वं दंशुभिरिदं स्पृष्टं सर्वसञ्जायते शुचिः। क्रियते तत्क्वरः स्पर्शां जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन् संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यज्जुंस्ते तानि चान्यतः। सकलानि च सामानि निपतन्तिं त्वदङ्गतः ऋङ्गयस्त्वं जगन्नाथ त्वमेय च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं स्तोतव्यं श्रद्धया नरैः शिष्यो भूत्या समाधिस्थो दत्त्वा देयं गुरोरपि। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचे स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदी छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणे। उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डौ गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते। आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीपद्मिनी समरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरिजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्तास्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमखसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च। दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगवतीश्वरमाश्रयामि। आदित्यमार्तजनराक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलात्मकृपाविलासै दीर्घायुरथर्बलवीर्यसुतादिकानि। अथ श्री सूर्यस्तोत्रम्। देवा ऊचुः। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नां धामवते नमः। ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिःस्वरूपाय विशुद्धायामलात्मने चक्रिणे संगिने धाम्ने साङ्गिणे पद्मिने नमः। वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्वायापि स्वरूपायात्ममूर्तये सर्वकारणभूताय निष्ठाये ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथादीनकृते नमः। सर्वरिहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वं दंसुभिरिदं स्पृष्टं सर्वसञ्जायते शुचिः। क्रियते तत्क्वरः स्पर्शां जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन् संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यज्जुंस्ते तानि चान्यतः। सकलानि च सामानि निपतन्तिं त्वदङ्गतः ऋङ्गयस्त्वं जगन्नाथ त्वमेय च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः समनं कुरु। इदं स्तोत्रवरं रम्यं स्तोतव्यं श्रद्धया नरैः शिष्यो भूत्या समाधिस्थो दत्त्वा देयं गुरोरपि। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचे स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदि छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु श्रीकृणि। उरु पातु सुरश्रेष्ठो जानुनि पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्।